श्रीशुक उवाच आराध्य देवदेवेशं शङ्करं लोकशङ्करं तपसा तोषयित्वा तं कैलासगिरिवासिनम् रुक्मिण्यान्तनयं लेभे दग्धं कामं पुनर्हरिः वीरं प्रद्युम्ननामानं रूपौदार्यगुणान्वितम् पुत्रार्थमीश्वरं दृष्ट्वा स्वयं लब्धवरो हरिः अवापकीदृशं पुत्रं किन्नामानं वदस्व मे कामस्तु वासुदेवांशो दग्धः प्राग्रुद्रमन्युना देहोपपत्तये भूयस्तमेव प्रत्यपद्यत स एव जातो वैदर्भ्यां कृष्णवीर्यसमुद्भवः प्रद्युम्न इति विख्यातः सर्वतो नवमः पितुः तं शम्बरः कामरूपी हृत्वा तोकमनिर्दशम् स विदित्वात्मनः शत्रुं पास्योदन्वत्यगाद्गृहम् तन्निर्जगार बलवान् मीनः सोऽप्यपरैः सह वृतो जालेन महता गृहीतो मत्स्यजीविभिः तं शम्बराय कैवर्ता उपाजह्रुरुपायनम् सूदामहानसन्नीत्वा वद्यन् स्वधितिनाद्भुतम् दृष्ट्वा तदुदरे बालं मायावत्यैन्यवेदयन् नारदो कथयत् सर्वं तस्याः शङ्कितचेतसः बालस्य तत्त्वमुत्पत्तिं मत्स्योदरनिवेशनम् सा च कामस्य वै पत्नी रतिर्नाम यशस्विनी पत्युर्निर्दग्धदेहस्य देहोत्पत्तिं प्रतीक्षति निरूपिता शम्बरेण सा सूपौदनसाधने कामदेवं शिशुं बुद्ध्वा चक्रे स्नेहं सदार्भके नातिदीर्घेण कालेन स कार्ष्णीरूढयौवनः जनयामास नारीणां वीक्षन्तीनां च विभ्रमम् सा तं पतिं पद्मदलायते क्षणं प्रलम्बबाहुन्नरलोकसुन्दरम् सव्रीडहासोत्तमविभ्रमेक्षितैः प्रीत्योपतस्थे रतिरात्मनो धनैः तामाह भगवान् कार्ष्णिर्मातस्ते मतिरन्यथा मातृभावमतिक्रम्य वर्तसे कामिनीव मे रतिरुवाच भवान्नारायणसुतः शम्बरेणाहृतो गृहात् अहन्तेऽधिकृता पत्नी रतिः कामो भवान् प्रभो एष त्वान्निर्दशं सिन्धावक्षिपच्छम्बरोऽसुरः मत्स्योग्रसीत्तदुदरादिह प्राप्तो भवान् प्रभो तमिमं जहि दुर्धर्षं दुर्जयं शत्रुमात्मनः मायाशतविदं त्वं च मायाभिर्मोहनादिभिः परिशोचति ते माता कुररीव गतप्रजा पुत्रस्नेहाकुलादीना विवत्सा गौरिवातुरा प्रभाष्यैवं ददौ विद्यां प्रद्युम्नाय महात्मने मायावती महामाया सर्वमाया विनाशिनीम् स च शम्बरमभ्येत्य संयुगाय समाह्वयत् अवष्टभ्यौष्ठमाक्षेपैः क्षिपन् सञ्जनयन् कलिम् सोऽधिक्षिप्तो दुर्वचोभिः पदाहत इवोरगः निश्चक्रामगदापाणिरमर्षात्ताम्रलोचनः गदामाविध्यतरसा प्रद्युम्नाय महात्मने प्रक्षिप्य व्यनदन्नादं वज्रनिष्पेषनिष्ठुरम् तामापतन्तीं भगवान् प्रद्युम्नो गदया गदाम् अपास्य शत्रवे क्रुद्धः प्राहिणोत्स्वगदान्नदन् स च मायां समाश्रित्य दैतेयीं मयदर्शिताम् निर्ममेष्ममयं वर्षं कार्ष्णौ वैहायसोऽसुरः बाध्यमानोष्मवर्षेण रौग्मिणेयो महारथः सत्त्वात्मिकां महाविद्यां सर्वमायोपमर्दिनीम् ततो गौह्यकगान्धर्वपैशाचोरगराक्षसीः प्रायुन्तशतशो दैत्यः कार्ष्णिर्व्यधमयत्सताः निशातमसि मुद्यम्य सकीरीटं सकुण्डलम् शम्बरस्य शिरः कायात् ताम्रश्मश्वरोजसा हरत्
आकीर्यमाणो दिविजैस्तुवद्भिः कुसुमोत्करैः भार्ययाम्बरचारिण्या पुरन्नीतो विहायसा अन्तःपुरवरं राजन् ललनाशतसङ्कुलम् विवेशपत्न्या गगनाद्विद्युतेव बलाहकः तं दृष्ट्वा जलदश्यामं पीतकौशेयवाससं प्रलम्बबाहुं ताम्राक्षं सुस्मितं रुचिराननम् अलङ्कृतमुखाम्भोजन्नीलवक्त्रालकालिभिः कृष्णं मत्वा स्त्रियो भीता निलिल्युस्तत्र तत्रः उपधार्य शनैरीषद्वैलक्षण्येन योषितः उपजग्मुः प्रमुदिताः सस्त्रीरत्नं शुचिस्मिताः अथ तत्रासितापाङ्गी वैदर्भी वल्गुभाषिणी अस्मरत्स्वसुतन्नष्टं स्नेहस्रुतपयोधरा कोऽन्वयन्नरवैडूर्यः कस्य वा कमलेक्षणः धृतः कया वा जठरे केयं लब्धाथ केन वा मम चाप्यात्मजो नष्टो नीतो वा सूतिका गृहात् एतत्तुल्यवयोरूपो यदि जीवति कुत्रचित् कथं त्वनेन सम्प्राप्तं सारूप्यं शार्ङ्गधन्वनः आकृत्यावयवैर्गत्या स्वरहासावलोकनैः स एव वा भवेन्नूनं यो मे गर्भे धृतोर्भकः अमुष्मिन् प्रीतिरधिका वामस्फुरति मे भुजः एवं मीमांसमानायां वैदर्भ्यां देवकीसुतः देवकी वसुदेवाभ्यां नारदेन महात्मना अन्यैश्च यादवश्रेष्ठैरुत्तमश्लोक आविशत् विदितार्थोऽपि भगवांस्तूष्णीमास जनार्दनः नारदो कथयत्सर्वं शम्बराहरणादिकम् तच्छ्रुत्वा महदाश्चर्यं कृष्णान्तः पुरयोषितः देवकी वासुदेवौ च कृष्णरामौ तथा स्त्रियः दम्पती तौ परिष्वज्य रुक्मिणी च ययुर्मुदम् नष्टं प्रद्युम्नमायातमाकर्ण्यद्वारकौकसः अहो मृत इवायातो बालो दिष्ट्येति चाब्रुवन् यं वै मुहुः पितृसरूपनिजेशभावा तन्मातरो मनसि जार्द्रहृदोरुभावाः चित्रन्न तत्खलु रमास्पदबिम्बभूते कामे स्मरेक्ष्यविषये किमुतान्यनार्यः श्रीशुक उवाच पौण्ड्रको नाम राजा वै तस्मिन् काले कुरुद्वः द्वारकां वृष्णिनिलयान्निरुध्य बहुसैनिकः मर्दयामास कृष्णेन विदित्वा रहितान्निशि तं कामपालः शैनेयो वसुदेवोद्धवादयः उग्रसेनश्च कौरव्यये चान्ये यदुपुङ्गवाः तर्पयामासुरायान्तं कालयोग्यमिवातिथिम् राजोवाच कश्चासौ पौण्ड्रको नाम कस्मिन् देशे महीपतिः कस्य वा तनयो ब्रह्मन् सर्वमेतद्वदस्व मे श्रीशुक उवाच अपुत्रः काशिराजो वै कन्यां सुतनुसंज्ञिताम् प्रायच्छद्वसुदेवाय राज्यशुल्कां कुरुद्वः तत्र जज्ञे महाबाहुर्दिवाकरसमद्युतिः कुमारः पौण्ड्रको नाम बलवीर्यमदान्वितः वसुदेवसुतत्वाच्च वासुदेवेति शब्दितः जाते तस्मिन् महाराजो वसुदेवो महाद्युतिः राज्यं तस्मिन् समारोप्य सकोशबलवाहनम् उवाहकं सावरजान् देवकीं देवतोपमाम् निरुद्धो भोजराजेन कंसेनानकदुन्दुभिः कदाचिदपि न प्रायात् करवीरपुरीमपि असह्यं मातृसापत्न्यमभ्रातृत्वं तथात्मनः स्मरमाणः स काशीशो यदूनुद्विजते निशम् स कृष्णरहितां श्रुत्वा समेत्य द्वारकान्निशि विमृद्य बलभद्रेण शैने येनापि निर्जितः निहतानेकसाहस्रहयकुञ्जरसैनिकः
जगाम परशर्वर्यां पुरीं वाराणसीं नृप। प्रभातायान्तु शर्वर्यां हरिर्बदरिकाश्रमात् आययौ तार्क्ष्यमारुह्य द्वारकां रामपालिताम्। सपताकैः सार्ध्यपाद्यैर्यदुवृष्ण्यन्धकादिभिः अभिवर्णितवृत्तान्तः प्राविशत् केशवः सभाम्। कदाचित् पौण्ड्रको नाम काशीराजः प्रतापवान् वासुदेवोऽहमित्यज्ञो दूतं कृष्णाय प्राहिणोत्। त्वं वासुदेवो भगवानवतीर्णो जगत्पतिः इति प्रस्तोभितो बालैर्मेने स्वात्मानमच्युतम्। दूतस्तु द्वारकामेत्य सभायामास्थितं हरिम् कृष्णं कमलपत्राक्षं राजसन्देशमब्रवीत्। वासुदेवोऽवतीर्णोऽहमेक एव न चापरः भूतानामनुकम्पार्थं त्वं तु मिथ्याभिधान्त्यज। यानि त्वमस्मच्चिह्नानि मौढ्याद्बिभर्ष्य भीतवत् त्यक्त्वैहि मा त्वं शरणं नो चेद्देहि ममाहवम्। कत्थनं तदुपाकर्ण्य पौण्ड्रकस्याल्पमेधसः उच्चकैरुग्रसेनाद्याः सभ्याः प्रजहसुस्तदा। उवाच दूतं भगवान् परिहासकथामनु उत्स्रक्ष्ये मूढचिह्नानि यैस्त्वमेवं विकत्थसे। मुखं तव विधायाज्ञकङ्कगृध्रबलैर्वृतं शयिष्यसे हतस्तत्र भविता शरणं शुनाम्। इति दूतस्तदाक्षेपं स्वामिने सर्वमाहरत्। कृष्णोऽपि रथमारुह्य प्रायात् काशीं ससैनिकः पौण्ड्रकोऽपि तदुद्योगमुपलभ्य महारथः अक्षौहिणीभिः सहितो निश्चक्रामपुराद्रुतम्। तमायान्तं रथोपस्थे सुवर्णगरुडे स्थितम् सुवर्णबाहुयुगलमपश्यत् पौण्ड्रकं हरिः। शङ्खार्यसि गदाशार्ङ्गं श्रीवत्साद्युपलक्षितम् बिभ्राणं कौस्तुभमणिं वनमालाविभूषितम्। कौशेयवाससी पीते वसानं गरुडध्वजम् आमुक्तमाल्याभरणं स्फुरन्मकरकुण्डलम्। दृष्ट्वा तमात्मना साम्यं कृत्रिमाकारमास्थितम् यथा नटं रङ्गगतं विजहासभृशं हरिः। क्षणेन तं काशीपतेः सैनिका दृढधन्विनः शरैराच्छादयामासुर्मेघाः शैलमिवाम्भसा। केचिद्राजन् रथानश्वानास्थाय रणमूर्धनि शूलैर्गदाभिः परिघैः शक्तृष्टिप्रासतोमरैः असिभिः पट्टसैर्बाणैः प्रहरन्नरयो हरिम्। तस्य काशीपतेर्मित्रं पार्ष्णिग्राहो परो नृपः अक्षौहिणीभिस्तिसृभिरुपायान् नृपसङ्गरम्। कृष्णस्तु तत्पौण्ड्रककाशिराजयोर्बलं गजस्यन्दनवाजिपत्तिमत् गदासि चक्रेषुभिरार्दयद्भृशं यथा युगान्ते हुतभुक्प्रभाज्वलन्। आयोधनं तद्रथवाजिकुञ्जरद्विपत्खरोष्ट्रैरिषुणावखण्डितैः बभौ च तन्मानवहं मनस्विनामाक्रीडनं भूतपतेरिवोल्बणम्। अथाह पौण्ड्रकं शौरिर्भो भो पौण्ड्रक यद्भवान् दूतवाक्येन मामाह तान्यस्त्राण्युत्सृजामि ते। त्याजयिष्येऽभिधानं मे यत्त्वयाद्यमृषा कृतम् व्रजामि शरणं तेऽद्य यदि नेच्छामि संयुगम्। इति क्षिप्त्वा शितैर्बाणैर्विरथीकृत्य पौण्ड्रकम् शिरोहरद्रथाङ्गेन वज्रेणेन्द्रो यथा गिरेः तथा काशीपतेः कायाच्छिर उत्कृत्य पत्रिभिः न्यपातयत् काशीपुर्यां पद्मकोशमिवानिलः। एवं मत्सरिणं हत्वा पौण्ड्रकं ससखं हरिः द्वारकामाविशत्सिद्धैर्गीयमानकथामृतः। शिरः पतितमालोक्य राजद्वारिसकुण्डलम् किमिदं कस्य वा वक्त्रमिति संशयिरे जनाः।
राज्ञः काशीपतेर्ज्ञात्वा महिष्यः पुत्रबान्धवाः पौराः शोकहता राजन्नाथनाथेत्युपाद्रवन् सुदक्षिणस्तस्य सुतः कृत्वा संस्थाविधिं पितुः निहत्य पितृहन्तारं यास्याम्यपचितिं पितुः इत्यात्मनाभिसन्धाय सोपाध्यायो महेश्वरम् सुदक्षिणोर्चयामास परमेण समाधिना प्रीतो विमुक्ते भगवांस्तस्मै वरमदाद्भवः पितृहन्तुर्वधोपायं स वव्रे वरमीप्सितम् दक्षिणाग्निं परिचरब्राह्मणैः सह ऋत्विजः अभिचारविधानेन स चाग्निः प्रमथैर्वृतः साधयिष्यति सङ्कल्पमब्रह्मण्ये प्रयोजितः इत्यादिष्टस्तथा चक्रे कृष्णायाभिचरन् नृप ततोऽग्निरुत्थितः कुण्डान्मूर्तिमानतिभीषणः तप्तताम्रशिखाश्मश्रुरङ्गारोद्गारिलोचनः दंष्ट्रोग्रभ्रुकुटीदन्तकठोरास्य स्वजिह्वया आलिहंसृक्किणीरक्ते विधुन्वन् त्रिशिखं ज्वलत् पद्भ्यान्तालप्रमाणाभ्यां कम्पयन् धरणीतलम् सोऽभ्यधावद्वृतो भूतैर्द्वारकां प्रदहन् दिशः तमाभिचारदहनमायान्तं द्वारकौकसः विलोक्य तत्र सुस्सर्वे वनदाहे यथा मृगाः अक्षैः सभायां क्रीडन्तं भगवन्तं भयातुराः त्राहि त्राहीति लोकेशं वह्नेः प्रदहतः पुरम् श्रुत्वा तज्जनवैक्लव्यं दृष्ट्वा स्वानां च सङ्कटम् धरणीशः प्रहस्याहमाभैष्टेत्यवितास्म्यहम् सर्वस्यान्तर्बहिः सोऽथकृत्यां माहेश्वरीं विभुः विज्ञाय तद्विघातार्थं पार्श्वस्थं चक्रमादिशत् तत्सूर्यकोटिप्रतिमं सुदर्शनं जाज्वल्यमानं प्रभयानलप्रभम् स्वतेजसा खङ्ककुभोथरोदसी चक्रं मुकुन्दस्य झटित्यपूरयत् कृत्यानलः प्रतिहतः सरथाङ्गपाणेरस्त्रौजसा नृपविभग्नमुखो निवृत्तः वाराणसीं प्रतिसमेत्य सुदक्षिणं तं सन्निर्जितं समदहत् स्वकृतोऽभिचारः चक्रं च विष्णोस्तदनुप्रविष्टं वाराणसीं साट्टसभालयापणाम् सगोपुराट्टालककोष्ठतोरणां सकोशहस्त्यश्ववरूथमन्दिराम् दग्ध्वा वाराणसीं सर्वां विष्णुचक्रं सुदर्शनम् भूयः पार्श्वमुपातिष्ठत् कृष्णस्याक्लिष्टकर्मणः य एतत् श्रावयेन्मर्त्य उत्तमश्लोकविक्रमम् समाहितो वा शृणुयात् सर्वपापैः प्रमुच्यते तावुभौ सर्वपापेभ्यो ब्रह्महत्यादिभिर्नृप विमुच्य देहावसाने विष्णुलोकं प्रयास्यतः। श्रीशुक उवाच अथैकदा द्वारवत्यां वसतो रामकृष्णयोः सूर्योपरागः सुमहानासीत् कल्पक्षये यथा तज्ज्ञात्वा मनुजा राजन् पुरस्तादेव सर्वशः स्यमन्तपञ्चकं क्षेत्रं जग्मुश्रेयो विधित्सया निःक्षत्रियां महीं कुर्वन् रामः शस्त्रभृतां वरः नृपाणां रुधिरौघेण यत्र चक्रे महाह्रदान् ईजे च भगवान् रामो यत्रास्पृष्टोऽपि कर्मणा लोकस्य सङ्ग्रहायेषो यथान्योघापनुत्तये महत्यां तीर्थयात्रायां तत्रागुर्भारतीः प्रजाः कृष्णः षोडशसाहस्रमहिषीशिबिकान्वितः पुत्रपौत्रजनानीकैर्वारकान्ताकरेणुभिः नगरस्त्रीकदम्बैश्च प्रियसार्थैश्च संयुतः वृष्णयश्च तथा क्रूरवसुदेवगदादयः ययुर्भारत तत्क्षेत्रं स्वमघङ्क्षपयिष्णवः शठप्रद्युम्नसाम्बाश्च सुवज्रोद्धवसारणाः आहुकं कृतवर्माणं संस्थाप्य पुररक्षणे
ते रथैर्देवविख्यातैर्हयैश्च तरलप्रभैः गजैर्बृहद्भिरभ्राभैर्नृभिर्विद्याधरद्युभिः व्यरोचन्तमहाभागाः पथिकाञ्चनमालिनः वेदवादित्रनिर्घोषैः शङ्खदुन्दुभिनिस्वनैः गायन्तः कृष्णकृष्णेति गोविन्देति च सन्ततम् ककुभः पूरयन्नादैर्जग्मुः सर्वे कुरुद्वः समन्तपञ्चकम् प्राप्य क्षेत्रम् त्रैलोक्यविश्रुतम् तृणैः पर्णैस्तथा काष्ठैश्चक्रिरे भवनानि च कम्बलाजिनवस्त्राणाम् शिबिराणि महीभृताम् आसन् विचित्ररूपाणि शतशोत्थसहस्रशः तत्रा जग्मुर्नृपानेके ब्राह्मणाश्च सहस्रशः वैश्याः शूद्राश्च निःसङ्ख्या ये चान्ये वर्णनिन्दिताः ऋषयश्च महात्मानो विख्याताः संशितव्रताः सोपाध्यायाः साग्निहोत्राः स्नातका गृहमेधिनः अन्धाश्च बधिराश्चैव कुब्जवामनपण्डकाः व्यङ्गाजडाश्च मूकाश्च कर्मक्षयमभीप्सवः गोविन्दचरणाम्भोजरेणुरञ्जितमस्तकाः कटकाङ्गदकेयूरहारकुण्डलभूषणाः स्रग्गन्धदिव्यवसनाः कलत्रैः खेचरा इव तत्र स्नात्वा महाभागा उपोष्य सुसमाहिताः ब्राह्मणेभ्यो ददुर्धेनूर्वासस्रगृग्ममालिनीः रामह्रदेषु विधिवत् पुनराप्लुत्य वृष्णयः ददुस्वन्नन् द्विजाग्र्येभ्यः कृष्णेनो भक्तिरस्त्विति स्वयं च तदनुज्ञाता वृष्णयः कृष्णदेवताः भुक्त्वोपविविशुः कामं स्निग्धच्छायाङ्घ्रिपाङ्घ्रिषु तत्रागतांस्ते ददृशुः सुहृत्सम्बन्धिनो नृपान् मत्स्योषीनरकौसल्यविदर्भकुरुसृञ्जयान् काम्बोजकेकयान् मद्रान् कुन्तिगान् धारकेरलान् अन्यांश्चैवात्मपक्षीयान् परांश्च शतशो नृपान् नन्दादीन् सुहृदो गोपान् गोपीश्चोत्कण्ठिताश्चिरम् अन्योन्यसन्दर्शनहर्षरंहसा प्रोत्फुल्लः प्वद्वक्त्रसरोरुहः श्रियः आश्लिष्यगाढन्नयनैः स्रवज्जलाः हृष्यत्वचोरुद्धगिरो ययुर्मुदम् स्त्रियश्च संवीक्ष्य मिथोति सौहृदाः सचापलापाङ्गदृशोभिरेभिरे स्तनैस्तनान् कुङ्कुमपङ्करूषितान् निहत्य दोर्भ्यां प्रणयाश्रुलोचनाः ततोऽभिवाद्यते वृद्धान् यवीयैरभिवादिताः स्वागतं कुशलं पृष्ट्वा चक्रुः कृष्णकथां मिथः पृथा भ्रातॄन् स्वश्रूरुर्वीक्ष्य तत्पुत्रान् पितरावपि भ्रातृपत्नीर्मुकुन्दं च जहौ संकथया शुचः कुन्त्युवाच आर्यभ्रातरहं मन्ये आत्मानमकृताशिषम् यत आपत्सु मद्वार्तान्नानुस्मरथ सत्तमाः सुहृदो ज्ञातयः पुत्रा भ्रातरः पितरावपि नानुस्मरन्ति स्वजनं यस्य दैवमदक्षिणम् वसुदेव उवाच अम्बमास्मानसूयेथा देवक्रीडनकान्नरान् ईशस्य हि वशे लोकः कुरुते कार्यतेऽथवा कंसप्रतापिताः सर्वे वयं यातादिशो दश एतर्ह्येव पुनस्थानं दैवेनासादिताः स्वसः श्रीशुक उवाच वसुदेवोग्रसेनाद्यैर्यदुभिः सेविता नृपाः आसन्नच्युतसन्दर्शपरमानन्दनिर्वृताः भीष्मो द्रोणोऽम्बिकापुत्रो गान्धारी ससुता तथा सदाराः पाण्डवाः कुन्ती सञ्जयो विदुरः कृपः कुन्तिभोजो विराटश्च भीष्मको नग्नजिन्महान् पुरुजिद्रुपदः शैब्यो धृष्टकेतुश्च काशिराट् दमघोषो विशालाक्षो मैथिलो मद्रकैकयाः युधामन्युः सुशर्मा च ससुता बाह्लिकादयः
राजानोऽन्ये च राजेन्द्रयुधिष्ठिरमनुव्रताः श्रीनिकेतं वपुः शौरेः सस्त्रीका वीक्ष्य विस्मिताः। अथ ते रामकृष्णाभ्यां सम्यक् प्राप्तसमर्हणाः प्रशशंसुर्मुदा युक्तास्तुष्टाः कृष्णपरिग्रहान्। अहो भोजपते यूयं जन्मभाजो नृणामिह यत्पश्यथा सकृत्कृष्णं दुर्दर्शमपि योगिनाम्। यन्निःसृतं जगदिदं सकलं पुनातिपादावने जनपयस्तु वचश्च शास्त्रम्। भूः कालभर्जितभगापि यदङ्घ्रिपद्मस्पर्शेद्धशक्तिरभिवर्षति नोऽखिलार्थान्। तद्दर्शनस्पर्शनानुपथ प्रजल्पशय्यासनाशनसयौवनपिण्डबन्धाः येषां गृहे निरयवर्त्मनि वर्तताञ्च स्वर्गापवर्गविरमः स्वयमास विष्णुः। नन्दस्तत्र यदून् प्राप्तान् श्रुत्वा कृष्णपुरोगमान् तत्रागमद्वृतो गोपैस्तरसा तद्दिदृक्षया। तन्दृष्ट्वा वृष्णयो हृष्टास्तन्वः प्राणमिवोत्थिताः परिशस्वजिरे गाढं चिरदर्शनकातराः। वसुदेवः परिष्वज्य सम्प्रीतः प्रेमविह्वलः स्मरन् कंसकृतान् क्लेशान् पुत्रन्यासं च गोकुले। कृष्णरामौ परिष्वज्य पितरावभिवाद्य च न किञ्चनोचतुः प्रेम्णा साश्रुकण्ठौ कुरुद्वः। तावुत्सङ्गं समारोप्य बाहुभ्यां परिरभ्य च यशोदा च महाभागा सुतौ विजहतुः शुचः। रोहिणी देवकी चैव परिष्वज्य व्रजेश्वरीम् स्मरन्त्यौ तत्कृतां मैत्रीं बाष्पकण्ठे समूचतुः। को विस्मरेत वां मैत्रीमनुवृत्तां व्रजेश्वरी अप्यवाप्यैन्द्रमैश्वर्यं यस्या नेह प्रतिक्रिया। एतावदृष्टपितरौ युवयोस्म पित्रोः सम्प्रीणनाभ्युदयपोषणपालनानि। प्राप्योषतुर्भवति पक्ष्मः यद्वदक्ष्णोर्न्यस्तावकुत्र च भयौ न सतां परस्तात्। गोप्यश्च कृष्णमुपलभ्य चिरादभीष्टं यत्प्रेक्षणे दृशिषु पक्ष्मकृतं शपन्ति। दृग्भिर्हृदि कृतमलं परिरभ्य सद्यस्तद्भावमापुरपि नित्ययुजान् दुरापम्। भगवांस्तास्तथा भूता विविक्त उपसङ्गताः आश्लिष्यानामयं पृष्ट्वा प्रहसन्निदमब्रवीत्। श्रीभगवानुवाच अपि स्मरथ नः सख्यस्वानामर्थचिकीर्षवः गतांश्चिरायितानन्यासङ्गात् कृपणचेतसः। अवबुद्ध्य यथास्मासु इदमेव विशङ्कये नूनं भूतानि भगवान् युनक्ति वियुनक्ति च। वायुर्यथा घनानीकं तृणतूलरजांसि च संयोज्य क्षिपते भूयस्तथा भूतानि भूतकृत्। मयि भक्तिर्हि भूतानाममृतत्वाय कल्पते दिष्ट्यासीन्मयि सुस्नेहो भवतीनां मुदावहः। अहं हि सर्वभूतानामादिरन्तोऽन्तरं बहिः भौतिकानां यथा स्वं वा भूर्वायुर्ज्योतिरङ्गनाः। एवमेतानि भूतानि भूतेष्वात्मात्मना ततः उभयं मय्यथ परे पश्यताथ तमक्षरे। श्रीशुक उवाच अध्यात्मशिक्षया गोप्य एवं कृष्णेन शिक्षिताः तदनुस्मरणध्वस्तजीवकोशास्तमध्यगुः। नतास्मते नाथ पदारविन्दं योगेश्वरैर्हृदि विचिन्त्यमगाधबोधैः। संसारकूपपतितोत्तरणावलम्बं गेहञ्जुषामपि मनस्युदीयात् सदा नः। श्रीशुक उवाच तथानुगृह्य भगवान् गोपीनां स गुरुर्गतिः युधिष्ठिरमथापृच्छत् सर्वांश्च सुहृदो व्ययम्। त एवं लोकनाथेन परिपृच्छ्य सुसत्कृताः प्रत्यूचुर्हृष्टमनसस्तत्पादेक्षाहतां हसः। कुतो शिवस्त्वच्चरणाम्बुजासवं महन्मनस्तो मुखनिःसृतं क्वचित्
पिबन्ति ये कर्णपुटैरलं प्रभो देहं भृतस्तत्कृतमुच्छ्वसन्ति तन्त्वात्मधाम विबुधात्मगतिं त्र्यवस्थमानन्दसंप्लवमखण्डविकुण्ठबोधम् कालोपसृष्टनिगमावपनात्तयोगमायाकृतिं परमहंसगतिं नताः स्मः इत्युत्तमश्लोकशिखामणिञ्जनेष्वभिष्टुवत्स्वच्युतकौरवस्त्रियः समेत्य गोविन्दकथां मिथो गृणन्नृलोकगीतां शृणु वर्णयामि ते। द्रौपद्युवाच हे वैदर्भ्यच्युतो भद्रे हे जाम्बवति कौसले हे सत्यभामे कालिन्दिशैब्ये रोहिणीलक्षणे हे कृष्णपत्न्य एतन्नो ब्रूतवो भगवान् स्वयम् उपयेमे यथा लोकमनुकुर्वन् स्वमायया। रुक्मिण्युवाच चैद्यायमार्पयितुमुद्यतकार्मुकेषु राजस्वशेषभटशेखरिताङ्घ्रिरेणुः निन्ये मृगेन्द्र इव भागमजावियूथात् तच्छ्रीनिकेतचरणाब्जसमर्चनाय। सत्यभामोवाच यो मे सनाभिवधतप्तहृदा ततेन लिप्ताभिशापमपमारष्टुमुपाजहार जित्वर्क्षराजमथ रत्नमदात् स तेन नीतच्छिदादिशतमां प्रभवेऽपि दत्ताम्। जाम्बवत्युवाच आज्ञाय देहविकृतिं निजनाथ दैवं सीतापतिं त्रिनवहान्यमुनाभियुध्य ज्ञात्वावधीरणमुपाहरदर्हणं मां पादौ प्रगृह्य मणिना हममुष्यदासी। कालिन्द्युवाच तपश्चरन्तीमाज्ञाय स्वपादस्पर्शकाम्यया सख्योपेत्याग्रहीत्पाणिं योऽहं तद्गृहमार्जनी। मित्रविन्दोवाच यो मां स्वयंवर उपेत्य विजित्य भूपान् निन्येष्वयूथमिव चात्मबलिं द्विपारिः भ्रातॄंश्च मे पकुरुतस्वपुरं श्रियोगात् तस्यास्तु मेऽनुभवमङ्घ्यवने जनाम्भः। नीलोवाच सप्तोक्षणोऽतिबलवीर्यसुतीक्ष्णशृङ्गान् पित्रा कृतान् क्षितिपवीर्यपरीक्षणाय तान् वीरदुर्मदहनस्तरसा निगृह्य क्रीडन् बबन्ध यथा शिशवो जतोकान्। य इत्थं वीर्यशुल्कां मान् दासीभिश्चतुरङ्गिणीं पथि निर्जित्य राजन्यान् निन्ये तद्दास्यमस्तु मे। भद्रोवाच पिता मे मातुलेयाय स्वयमाहूय दत्तवान् कृष्णे कृष्णाय तच्चित्तामक्षौहिण्या सखीजनैः तस्य मे पादसंस्पर्शो भवेज्जन्मनि जन्मनि कर्मभिर्भ्राम्यमाणाया येन तच्छ्रेय आत्मनः। लक्षणोवाच ममापि राज्ञच्युतजन्मकर्म च श्रुत्वा मुहुर्नारदगीतमासः चित्तं मुकुन्दे किल पद्महस्तयावृतः स्वयं यस्तु विहाय लोकपान्। ज्ञात्वा मम मतं साध्विपिता दुहितृवत्सलः बृहत्सेन इति ख्यातस्तत्रोपायमचीकरत् यथा स्वयंवरे राज्ञिमत्स्यः पार्थेच्छया कृतः अयन्तु बहिराच्छन्नो दृश्यते सजले परम्। श्रुत्वैतत्सर्वतो भूपा आययुर्मत्पितुः पुरम् सर्वास्त्रशस्त्रतत्त्वज्ञाः सोपाध्यायाः सहस्रशः पित्रा सम्पूजिताः सर्वे यथा वीर्यं यथा वयः आददुः सशरं चापं वेद्धुं पार्षतिमद्धियः आदाय व्यसृजन् केचित् सज्जीकर्तुमनीश्वराः आकोट्याञ्ज्यां समाकृष्य पेतुरेके मुना हताः सज्जं कृत्वा परे वीराः प्राग्ज्योतिमगधेश्वरौ भीमो दुर्योधनः कर्णो नाविन्दंस्तदवस्थितिम् मत्स्याभासञ्जले दृष्ट्वा ज्ञात्वा च तदवस्थितिम् पार्थो यत्तो सृजद्बाणान्नाच्छिनत्पस्पृशे परम् राजन्येषु निवृत्तेषु भग्नमानेषु मानिषु भगवान् धनुरादाय सज्जं कृत्वाथ लीलया
तस्मिन् सन्धाय विशिखं मत्स्यं वीक्ष्य सकृज्जले छिन्नेषुणापातयत्तं सूर्ये चाभिजिति स्थिते दिवि दुन्दुभयो नेदुर्जयशब्दोपतद्भुवि देवाश्च कुसुमासारान् मुमुचुर्हर्षविह्वलाः तद्रङ्गमाविषमहङ्कलनोपुराभ्यां पद्भ्यां दिशो भ्रमयति चलपेशलाभ्याम् वृत्ते पिधाय परिधाय च कौशिकाग्रे सव्रीडः सवदना कबरीधृतस्रक् उन्नीय वक्त्रमुरुकुण्डलकुन्तलत्विड्गण्डस्थलं शिशिरः सकटाक्षमोक्षम् राज्ञो निरीक्ष्य परितश्यनकैर्मुरारेरंसेऽनुरक्तहृदया विदधे स्वमालाम् ततो मृदङ्गपटः शङ्खभेर्यानकादयः निनेदुर्नटनर्तक्यो ननृतुर्गायका जगुः एवं वृते भगवति मयेशे नृपयूथपाः न सेहिरेयाज्ञसेनिस्पर्धिनो हृच्छयातुराः मां रथं स समारोप्यलसद्धय चतुष्टयम् शार्ङ्गमुद्यम्य सन्नद्धस्तस्थावीशश्चतुर्भुजः दारुकश्चोदयामास काञ्चनोपस्करं रथम् मिषतां द्विषतां राज्ञिवृकाणां मृगराडिव ते त्वसज्जन्तराजन्या निषेद्धुं पथि केचन सम्यत्ता उद्धृतेष्वासा ग्रामसिंहा यथा हरिम् तेषार्गच्युतबाणौघैर्नुन्नबाह्वङ्घ्रिकन्धराः निपेतुः प्रधने केचिदेके सन्त्यज्य दुद्रुवुः ततः पुरीं पतिजयभूत्यलङ्कृताम् रविच्छदध्वजपटचित्रतोरणाम् कुशस्थलीं दिवि भुवि चाभिसंस्तुतां समाविशत् तरणिरिव स्वकेतनम् पिता मे पूजयामास सुहृत्सम्बन्धिबान्धवान् महार्हवासोऽलङ्कारैः शय्यासनपरिच्छदैः दासीभिः सर्वसम्पद्भिर्भटे भरथवाजिभिः आयुधानि महार्हाणि ददौ पूर्णस्य भक्तितः आत्मा रामस्य तस्येमा वयं वै गृहदासिकाः सर्वसङ्गनिवृत्त्याद्धा तपसा च बभूविमा महिष्यवूचुः भौमन्निहत्य सगणं युधितेन रुद्धा ज्ञात्वा च नः क्षितिजये हृतराजकन्याः निर्मथ्य संसृतिविमोक्षमपि स्मरन्तीः पादाम्बुजं परिनिनाय य आप्तकामः न वयं साध्विसाम्राज्यं स्वाराज्यं भौज्यमप्युत वैराज्यं पारमेष्ठ्यं वा आनन्त्यं वा हरेः पदम् कामयामः एतस्य श्रीमत्पादरजश्रियः कुचकुङ्कुमगन्धाढ्यं मूर्ध्ना वोढुङ्गदाभृतः व्रजस्त्रियो यद्वाञ्छन्ति पुलिन्द्यस्तृणवीरुधः गावश्चारयतो गोपैः पादस्पर्शं महात्मनः श्रीशुक उवाच श्रुत्वा पृथासु बलपुत्र्यथ याज्ञसेनी माधव्य इत्थमनुयाः परमप्रतीताः कृष्णेऽखिलात्मनि हरौ प्रणयानुबन्धं सर्वा विसिस्म्युरलमश्रुकलाकुलाक्ष्यः इति सम्भाष्यमाणासु स्त्रीभिस्त्रीषु नृभिर्नृषु आययुर्मुनयस्तत्र कृष्णरामदिदृक्षया द्वैपायनो नारदश्चच्यवनो देवलोऽसितः विश्वामित्रः शतानन्दो भरद्वाजोऽथ गौतमः रामः स शिष्यो भगवान् वसिष्ठो गालवो भृगुः पुलस्त्यः काश्यपोत्रिश्च मार्कण्डेयो बृहस्पतिः द्वितस्त्रितश्चैकतश्च ब्रह्मपुत्रस्तथाङ्गिराः अगस्त्यो याज्ञवल्क्यश्च वामदेवादयो परे तान् दृष्ट्वा सहसोत्थाय प्रागासीना नृपादयः पाण्डवाः कृष्णरामोऽयि च प्रणेमुर्लोकवन्दितान् तानानर्चुर्यथा सर्वे सह रामोच्युतोऽर्चयत् स्वागतासनपाद्यार्घ्यमाल्यधूपानुलेपनैः उवाच सुखमासीनान् भगवान् धर्मगुप्तनुः
सदसस्तस्य महतो यतवाचोऽनुशृण्वतः। श्रीभगवानुवाच अहो वयं जन्मभृतो लब्धं कार्त्स्न्येन तत्फलम् देवानामपि दुष्प्राप्यं यद्योगेश्वरदर्शनम्। किं स्वल्पतपसानृरूणामर्चायान् देवचक्षुषाम् दर्शनस्पर्शनप्रश्नप्रह्वपादार्चनादिकम्। न ह्यं मयानि तीर्थानि न देवामृच्छिलामयाः ते पुनन्त्युरुकालेन दर्शनादेव साधवः। नाग्निर्न सूर्यो न च चन्द्रतारकं न भूर्जलङ्खं श्वसनोऽथ वाङ्मनः उपासिता भेदकृतो हरन्त्यघं विपश्चितो घ्नन्ति मुहूर्तसेवया। यस्यात्मबुद्धिः कुणपे त्रिधातुके स्वधीः कलत्रादिषु भौम इज्यधीः यत्तीर्थबुद्धिश्च जलेन कर्हिचिज्जनेष्वभिज्ञेषु स एव गोखरः। श्रीशुक उवाच निशम्येत्थं भगवतः कृष्णस्याकुण्ठमेधसः वचो दुरन्वयं विप्रास्तूष्णीमासन् भ्रमद्धियः। चिरं विमृश्य मुनय ईश्वरस्येशितव्यताम् जनसङ्ग्रह इत्यूचु स्मयन्तस्तं जगद्गुरुम्। ऋषय ऊचुः यन्मायया तत्त्वविदुत्तमा वयं विमोहिता विश्वसृजा मधीश्वर। यदीशितव्या यतिगूढ ईहया अहो विचित्रं भगवद्विचेष्टितम्। अनीहयेतद्बहुधैक आत्मना सृजत्यवत्यत्ति न बध्यते यथा। भौमैर्हि भूमिर्बहुनामरूपिणी अहो विभूम्नश्चरितं विडम्बनम्। अथापि काले स्वजनाभिगुप्त्यै बिभर्षि सत्वं खलनिग्रहाय स्वलीलया वेदपथं सनातनं वर्णाश्रमात्मा पुरुषः परो भवान्। ब्रह्मते हृदयं शुक्लं तपस्वाध्यायसंयमैः यत्रोपलब्धं सुव्यक्तमव्यक्तं च ततः परम्। तस्माद्ब्रह्मकुलं ब्रह्मन् शास्त्रयोनेस्तवात्मनः सभाजयसि सद्धाम तद्ब्रह्मण्यगुणो भवान्। अद्य नो जन्म साफल्यं विद्यायास्तपसो दृशः त्वया सङ्गम्य सङ्गत्या यत्त्वन्न श्रेयसां परः। नमस्तस्मै भगवते कृष्णायाकुण्ठमेधसे स्वयोगमाययाच्छन्नमहिन्ने परमात्मने। नयं विदन्त्यमी भूपा एकारामाश्च वृष्णयः मायाजवनिकाच्छन्नमात्मानं कालमीश्वरम्। तस्याद्यते ददृशिमाघ्रिमघौघमर्षतीर्थास्पदं हृदि धृतं सुविपक्वयोगैः उत्सिक्तभक्त्युपहृताशयजीवकोशा आपुर्भवद्गतिमथानुगृहाण भक्तान्। श्रीशुक उवाच इत्यनुज्ञाप्यदाशार्हन् धृतराष्ट्रं युधिष्ठिरम् राजर्षिवर्यांस्तान् गन्तुं मुनयो दधिरे मनः। तद्वीक्ष्यताननुव्रज्य वसुदेवो महायशाः प्रणम्य चोपसङ्गृह्य बभाषेदं सुयन्त्रितः। वसुदेव उवाच नमो वः सर्वदेवेभ्यो ऋषयः श्रोतुमर्हथ कर्मणा कर्मनिर्हारो यथा स्यान्नस्तदुच्यताम्। नारद उवाच नातिचित्रमिदं विप्रा वसुदेवो बुभुत्सया कृष्णं मत्वार्भकं यन्नः पृच्छति श्रेय आत्मनः। सन्निकर्षो हि मर्त्यानामनादरणकारणम् गाङ्गं हित्वा यथान्योऽम्भस्तत्रत्यो याति शुद्धये। यस्यानुभूतिः कालेन लयोत्पत्त्यादिनास्य वै स्वतोऽन्यस्माच्च गुणतो न कुतश्च नरिष्यति। तं क्लेशकर्मपरिपाकगुणप्रवाहैरव्याहतानुभवमीश्वरमद्वितीयम् प्राणादिभिः स्वविषयैरुपगूढमज्ञो मेने स सूर्यमिव मेघहिमोपरागैः। अथोचुर्मुनयो राजन्नाभाष्यानकदुन्दुभिम् सर्वेषां शृण्वतां राज्ञां तथैवाच्युतरामयोः।
कर्मणा कर्मनिर्हार एष साधुनिरूपितः यच्छ्रद्धया यजेद्विष्णुं सर्वयज्ञेश्वरं मखैः चित्तस्योपशमो यो वै कविभिः शास्त्रचक्षुषा दर्शितः सुगमो योगो धर्मश्चात्ममुदावहः अयं स्वस्त्ययनः पन्था द्विजातेर्गृहमेधिनः यच्छ्रद्धयाप्तवित्तेन शुक्लेनेज्येत पूरुषः वित्तैषणां यज्ञदानैर्गृहैर्दारसुतैषणाम् आत्मलोकैषणामेवं कालेन विसृजेद्बुधः ग्रामे त्यक्तैषणाः सर्वे ययुर्धीरास्तपोवनम् ऋणैस्त्रिभिर्द्विजो जातो देवर्षिपितॄणां प्रभो यज्ञाध्ययनपुत्रैस्ताननिस्तीर्य त्यजन्पतेत् ब्रह्मचर्यसुताभ्यां वै ऋषिपित्रोर्महामते यज्ञैर्देवर्णमुन्मुच्य निरणो शरणो भवेत् वसुदेव भवान्नूनं भक्त्या परमया हरिं जगतामीश्वरं भेजे स यद्वां पुत्रतां गतः श्रीशुक उवाच तन्मुखैर्वचनं श्रुत्वा वसुदेवो महामनाः तान् ऋषीन् ऋत्विजो वव्रे मूर्ध्नानम्योपसृत्य च त एव मृषयो राजन्वृता धर्मेण धार्मिकम् तस्मिन्न याजयन् क्षेत्रे मखैरुत्तमकल्पकैः तद्दीक्षायां प्रवृत्तायां वृष्णयः पुष्करस्रजः स्नाताः सुवाससो राजन् राजानः सुष्ठ्वलङ्कृताः तन्महिष्यश्च मुदिता निष्ककण्ठ्यः सुवाससः दीक्षाशालामुपाजग्मुरालिप्ता वस्तुपाणयः नेदुर्मृदङ्गपटः शङ्खभैर्यानकादयः नर्तुर्नटनर्तक्यस्तुष्टुवः सूतमागधाः जगुःसुकण्ठ्यो गन्धर्व्यः सुगीतं सह भर्तृकाः तमभ्यषिञ्चन् विधिवद्भक्तमव्यग्रमृत्विजः पत्नीभिरष्टादशभिः सोमराजमिवोडुभिः ताभिर्दुकूलवलयहारनूपुरकुण्डलैः स्वलङ्कृताभिर्विभवैर्दीक्षितो जिनसंवृतः तस्यर्त्विजो महाराजनूत्नकौशेयवाससः सप्तादशविरेजुस्ते यथा वृत्रहणोध्वरे तदा रामश्च कृष्णश्च स्वैः स्वैर्बन्धुभिरन्वितौ रेजतुः स्वसुतैर्दारैर्जीवेशौ स्वविभूतिभिः ईजेऽनुयज्ञविधिना अग्निहोत्रादिलक्षणैः प्राकृतैर्वैकृतैर्यज्ञैर्द्रव्यज्ञानक्रियेश्वरम् अथर्त्विग्भ्यो ददात्काले यथाम्नातं सुदक्षिणाः स्वलङ्कृतेभ्योऽलङ्कृत्य गोभूकन्या महाधनाः पत्नी संज्ञाजावभृथैश्चरित्वाथ महर्षयः सस्नूरामः ह्रदे विप्रा यजमानपुरःसराः स्नातोऽलङ्कारवासांसि वन्दिभ्यो दात्तथा स्त्रियः ततः स्वलङ्कृतान् वर्णानाश्वभ्योऽन्येन पूजयत् बन्धून् सदारान् ससुतान् पारिबर्हेण भूयसा विदर्भकोसलकुरून् काशिकैकेयसृञ्जयान् सदस्यर्त्विक्सुरगणान् ऋभूतपितृचारणाः श्रीनिकेतमनुप्राप्य शंसन्तः प्रययुः क्रतुम् धृतराष्ट्रोऽनुजो द्रोणो भीष्मो द्रौणिः कृपस्तथा नारदो भगवान् व्यासः सुहृत्सम्बन्धिबान्धवाः बन्धून् परिष्वज्य यदून् सौहृदक्लिन्नचेतसः ययुर्विरहकृच्छ्रेण स्वदेशांश्चापरे जनाः नन्दस्तु सह गोपालैर्महत्या पूजयार्चितः कृष्णरामोऽग्रसेनाद्यैर्न्यवसद्बन्धुवत्सलः वसुदेवोऽञ्जसोत्तीर्य मनोरथमहार्णवम् सुहृद्रुतः प्रीतमनानन्दमाहकरे स्पृशन् वसुदेव उवाच भ्रातरीशकृतः पाशो नृणां यस्नेहसंज्ञितः
तन्दुस्त्यजमहं मन्ये सुराणामपि योगिनाम् अस्मास्वप्रतिकल्पोऽयं यत्कृतं ज्ञानसत्तमैः मैत्र्यर्पिता फला वापि न निवर्तेत कर्हिचित् प्रागकल्पास्तु कुशलं भ्रातर्वो नाचरेमहि अधुना श्रीमदान्धाक्षा न पश्यामः पुरः सतः मा राज्यश्रीरभूत्पुंसः श्रेयस्कामस्य मानद स्वजनान् भृत्यबन्धून् वा न पश्यति ययान्धदृक् एवं सौहृदशैथिल्यचित्त आनकदुन्दुभिः रुरोद तत्कृतां मैत्रीं स्मरन्नश्रुविलोचनः नन्दस्तु सख्युः प्रियकृत्प्रेम्णा गोविन्दरामयोः अद्यश्व इति मासां स्त्रीन् यदुभिर्मानितो वसत् ततः कामैः पूर्यमाणः सव्रजः सह बान्धवः परार्घ्याभरणक्षौमनानानर्घ्यपरिच्छदैः वसुदेवोग्रसेनाभ्यां कृष्णार्जुनबलादिभिः आदाय पारिबर्हन्तं यापितो यदुभिर्ययौ तदा गोप्यश्च गोपाश्च गोविन्दचरणाम्बुजे मनःक्षिप्तं पुनर्हर्तुमनीषा मधुरां ययुः द्रोणो भीष्मोऽङ्गराजश्च बाह्लीकविदुरादयः सपुत्रो धृतराष्ट्रश्च जग्मुस्वं स्वन्निकेतनम् अन्ये च सर्वराजानो देवयात्रार्थमागताः गते मासत्रये भूयस्वानेव विषयान्ययुः पाण्डवाश्च महात्मानः पृथा च नृपसत्तमा अनुज्ञाताः केशवेन बाष्पगद्गदभाषिणः शक्रप्रस्थं ययुः सर्वे स्वजनैः परिवारिताः बन्धुषु प्रतियातेषु वृष्णयः कृष्णदेवताः परिवार्य हृषीकेशं ययुर्द्वारावतीं पुरीम् श्रीशुक उवाच अथैकदात्मजौ प्राप्तौ कृतपादाभिवन्दनौ वसुदेवोऽभिनन्द्याह प्रीत्या सङ्कर्षणाच्युतौ मुनीनां वदतां श्रुत्वा पुत्रयोर्धामसूचकम् तद्वीर्यजातविस्रम्भः परिष्वज्याभ्यभाषत कृष्ण कृष्ण महायोगिन् सङ्कर्षणसनातन जाने वामस्य यत्साक्षात् प्रधानपुरुषौ परौ यत्र येन यतो यस्य यस्मै यद्यद्यथा यदा स्यादिदं भगवान् साक्षात् प्रधानपुरुषेश्वरः एतन्नानाविधं विश्वमात्मसृष्टमधोक्षज आत्मनानुप्रविश्यात्मन् प्राणान् जीवो बिभर्ष्यजः प्राणादीनां विश्वसृजां शक्तयो याः परस्यताः पारतन्त्र्याद्वैसादृश्याद्वयोः श्रेष्ठे च चेष्टितम् कान्तिस्तेजः प्रभासत्ता चन्द्राग्न्यर्कसविद्युताम् यत्स्थैर्यं भूभृतां भूमेर्वृत्तिर्गन्धोऽर्थतो भवान् तर्पणं प्राणनं चापान्द्रवत्वन्ताश्च तद्रसः ओजस्सहो बलं चेष्टा गतिर्वायोरियत्तव दिशां त्वमवकाशोऽसि शब्दस्त्वं स्फोट आश्रयः नादो वर्णस्त्वमोङ्कार आकृतीनां पृथक्कृतीः इन्द्रियं त्विन्द्रियाणां त्वं देवाश्च तदनुग्रहाः अवबोधो भवान् बुद्धेर्जीवस्यानुस्मृतिः सती भूतानामसि भूतादिरिन्द्रियाणां च तैजसम् वैकारिकं विकल्पानां प्रधानमनुषायिनाम् नश्वरेष्विह भावेषु तदसि त्वमनश्वरः यथा द्रव्यविकारेषु द्रव्यमात्रं निरूपितम् सत्वं रजस्तम इति गुणास्तद्वृत्तयश्च याः त्वय्यद्धा ब्रह्मणि परे कल्पिता योगमायया तस्मान्न सन्त्यमी भावा यर्हि त्वय्यविकल्पिताः त्वञ्चामीषु विकारेषु सदा व्यावहारिकः गुणप्रवाह एतस्मिन्न बुद्ध्वा त्वखिलात्मनः गतिं सूक्ष्मामबोधेन संसरन्तीह कर्मभिः
यदृच्छया नृतां प्राप्य सुकल्पामिह दुर्लभम् स्वार्थे प्रमत्तस्य वयोगतं त्वन्माययेश्वर असावहं ममैवैते देहे चास्यान्वयादिषु स्नेहपाशैर्निबध्नाति भवान् सर्वमिदं जगत् युवान्ननः सुतौ साक्षात् प्रधानपुरुषेश्वरौ भूभारदैत्यक्षपणे अवतीर्णौ तथान्विह तत्ते गतोऽस्म्यरणमद्यपदारविन्दमापन्नसंसृतिभयापहमार्तबन्धो एतावतालमलमिन्द्रियलालसेन मर्त्यात्मदृक् परे यदपत्यबुद्धिः सूतीगृहेण नु जगाद भवानजोनौ यद्यज्ञ इत्यनुयुगन्निजधर्मगुप्त्यै नानातनूर्गगनवद्विदधज्जहासि को वेद भूम्न उरुगाय विभूतिमायाम्। श्रीशुक उवाच आकर्ण्येत्थं पितुर्वाक्यं भगवान् सात्वतर्षभः प्रत्याह प्रश्रयानम्रः प्रहसन् श्लक्ष्णया गिरा वचो वः समवेतार्थं तातैतदुपमन्महे यन्नः पुत्रान् समुद्दिश्य तत्त्वग्राम उदाहृतः अहं यूयमसावार्य इमे च द्वारकौकसः सर्वेऽप्येव यदुश्रेष्ठविश्वं च सचराचरम् आत्मा ह्येकस्वयं ज्योतिर्नित्योऽन्यो निर्गुणो गुणैः आत्मसृष्टैस्तत्कृतेषु भूतेषु बहुधेयते खं वायुर्ज्योतिरापो भूस्तत्कृतेषु यथाशयम् आविस्तारोऽल्पभूर्येकनानात्वं यात्यसावपि एवं भगवता राजन् वसुदेव उदाहृतम् श्रुत्वा विनष्टनामाधिस्तूष्णीं प्रीतमना अभूत् अथ तत्र कुरुश्रेष्ठदेवकी सर्वदेवता श्रुत्वा नीतं गुरोः पुत्रमात्मजाभ्यां सुविस्मिता कृष्णरामौ समाश्राव्य पुत्रान् कंसविहिंसितान् स्मरन्ती कृपणा प्राह वैक्लव्यादश्रुलोचना देवक्युवाच राम रामाप्रमेयात्मन् कृष्णयोगेश्वरेश्वर वेदाहं वां विश्वसृजामीश्वरावादिपूरुषौ कालविध्वस्तसेतूनां राज्ञामुच्छास्त्रवर्तिनां भूमेर्भारायमाणानामवतीर्णोऽक्षयाय मे यस्यां शांशभागेन विश्वस्थित्युदयौ लयः भवन्ति किल विश्वात्मंस्तन्त्वाद्याहं गतिं गता चिरान्मृतसुतादाने गुरुणा किल चोदितौ आनिन्यथुः पितृस्थानाद् गुरवे गुरुदक्षिणाम् तथा मे कुरुतां कामं युवां योगेश्वरेश्वरौ भोजराजहतान् पुत्रान् कामये द्रष्टुमाहृतान्। श्रीशुक उवाच एवं संचोदितौ मात्रा रामकृष्णौ कुरुद्वः सुतलं संविविशतुर्योगमायामुपाश्रितौ तस्मिन् प्रविष्टा उपलभ्य दैत्यराड् विश्वात्मदैवं सुतरान् तथात्मनः तद्दर्शनाह्लादपरिप्लुताशयः सद्यः समुत्थाय ननामसान्वयः तयोः समानीय वरासने मुदा निविष्टयोस्तत्र महात्मनोस्तयोः दधारपादाववनिज्य तज्जलं सवृन्द आब्रह्म पुनद्यदम्बुभिः समर्हयामास महाविभूतिभिर्महार्हवस्त्राभरणानुलेपनैः स्रग्धूपदीपामृतभक्षणादिभिः स्वगोत्रवित्तात्मसमर्पणेन च स इन्द्रसेनो भगवत्पदाम्बुजं भ्रमन्मुहुः प्रेम विभिन्नया धिया बभाषहानन्दजलाकुले क्षणः प्रहृष्टरोमा नृपगद्गदाक्षरम् बलिरुवाच नमोऽनन्ताय महते नमः कृष्णाय वेधसे सांख्ययोगवितानाय ब्रह्मणे परमात्मने दर्शनं वां हि भूतानां दुष्प्रापमतिदुर्लभम् रजस्तमस्वभावानां यन्नः प्राप्तं यदृच्छया दैत्यदानवगन्धर्वसिद्धविद्याधरादयः
यक्षरक्षः पिशाचाश्च भूतप्रमथनायकाः विशुद्धसत्त्वधाम्न्यद्धा त्वयि शास्त्रशरीरिणी नित्यन्निबद्धवैरास्ते वयं चान्ये च तादृशाः केचनोद्बद्धवैरेण भक्ताः केचन कामतः न तथा सत्त्वसंरब्धाः सन्निकृष्टाः सुरादयः इदमित्थमिति प्रायस्तव योगेश्वरेश्वर न विदन्त्यपि योगेशा योगमायां कुतो वयम् तन्नः प्रसीद निरपेक्षविमृग्य युष्मत्पादारविन्दधिषणः स्वगृहान्धकूपात् निष्क्रम्य विश्वशरणाघ्युपलब्धवृत्तिः शान्तो यथैक उत सत्त्वसखैश्चरामि शाध्यस्मानीशितव्येष निष्कामान् कुरु नः प्रभो पुमान्यच्छ्रद्धया तिष्ठंश्चोदनाया विमुच्यते। श्रीभगवानुवाच आसन्मरीचे षट्पुत्रा ऊर्णायां प्रथमेन्तरे देवलञ्जहसुर्वीक्ष्य सुताञ्छपितुमुद्यतम् तेनासुरीमगुर्योनिममुना वद्यकर्मणा हिरण्यकशिपोः शापात् पुत्रास्ते योगमायया देवक्या जठरे जाता राजन् कंसविहिंसिताः सा तान् शोचत्यात्मजान् स्वांस्त इमे ध्यासतेऽन्तिके इतयेतान् प्रणेष्यामो मातृशोकापनुत्तये ततः शापविनिर्मुक्ता लोकं यास्यन्ति विज्वराः स्मरोद्गीतः परिष्वङ्गः पतङ्गः क्षुद्रभृद्घृणी षडिमे मत्प्रसादेन पुनर्यास्यन्ति मद्गतिम् इत्युक्त्वा तान् समादाय इन्द्रसेनेन पूजितौ पुनर्द्वारावतीमेत्य मातुः पुत्रानयच्छताम् तान् दृष्ट्वा बालकान् देवी पुत्रस्नेहस्रुतस्तनी परिष्वज्याङ्कमारोप्यमूर्ध्न्यजिघ्रदभीक्ष्णशः अपाययत्स्तनं प्रीता सुतस्पर्शपरिसृतं मोहिता मायया विष्णोर्यया सृष्टिः प्रवर्तते पीत्वा मृतं पयस्तस्या पीतशेषं गदाभृतः नारायणाङ्गसंस्पर्शप्रतिलब्धात्मदर्शनाः ते नमस्कृत्य गोविन्दं देवकीं पितरं बलम् मिषतां सर्वभूतानां ययुर्धाम विहाय सा तं दृष्ट्वा देवकी देवी मृतागमननिर्गमम् मेने सुविस्मिता मायां कृष्णसंसूचिता नृप एवं विधान्यद्भुतानि कृष्णस्य परमात्मनः वीर्याण्यनन्तवीर्यस्य सन्त्यनन्तानि भारत य इदमनुशृणोति श्रावयेद्वा मुरारेश्चरितममृतकीर्तेर्वर्णितं व्यासपुत्रैः जगदघभिदलं तद्भक्तसत्कर्णपूरं भगवति कृतचित्तो याति तत्क्षेमधाम। राजोवाच सर्वासां महिषीणां तु गोविन्दासक्तचेतसां मय्येव प्रेमवान् विष्णुरिति निश्चितचेतसाम् समः सर्वासु वा कृष्ण एकस्यां प्रेमवानुत तन्मेऽनुशंसतच्छ्रोतुं रतिरस्ति मम प्रभो। श्रीशुक उवाच महिषीणां तु सर्वासां प्रथमा भीष्मनन्दना प्रेमवानधिकं तस्यामिति प्रख्यातिरूर्जिता कदाचित् प्रेमकलहः केशवेन तया समम् कृतस्तच्छृणु कौरव्यकार्त्स्न्येन कथयामि ते कर्हिचित् सुखमासीनं स्वतल्पस्थं जगद्गुरुं पतिं पर्यचरद्भैष्मी व्यजनेन सखीजनैः ययेतल्लीलया विश्वं सृजत्यत्यवतीश्वरः स हि जातः स्वसेतूनां गोपीथाय यदुष्वजः तस्मिन्नन्तर्गृहे भ्राजन्मुक्तादामविलम्बिना विराजिते वितानेन दीपैर्मणिमयैरपि मल्लिकादामभिर्दिव्यैर्द्विरेफकुलनादितैः जालरन्ध्रप्रविष्टैश्च गोभिश्चन्द्रमसोरुणैः
पारिजातवनामोदवायुनोद्यानशालिना धूपैरागरवैराजञ्जालरन्ध्रविनिर्गतैः पयः फेननिभे शुभ्रे पर्यङ्के कशिपूत्तमे उपतस्थे सुखासीनं जगतामीश्वरं पतिम् बालव्यजनमादाय रत्नदण्डं सखीकरात् तेन विजयती देवी उपासाञ्चक्र ईश्वरम् सोपाच्युतं क्वणयति मणिनूपुराभ्यां रेजेऽङ्गुलीयवलयव्यजनाग्रहस्ता वस्त्रान्तगूढकुचकुङ्कुमशोणहारभासा नितम्बधृतया च परार्घ्यकाञ्च्या तां रुक्मिणीं श्रियमनन्यगतिं निरीक्ष्य या लीलया धृततनोरनुरूपरूपा प्रीतस्मयन्नलककुण्डलनिष्ककण्ठवक्त्रोल्लसत्स्मितसुधां हरिराबभाषे। श्रीभगवानुवाच राजपुत्रीप्सिता भूपैर्लोकपालविभूतिभिः महानुभावैः श्रीमद्भिरूपौदार्यबलोर्जितैः तान् प्राप्तानर्थिनो हित्वा चैद्यादीन् स्मरदुर्मदान् दत्ता भ्रात्रा स्वपित्रा च कस्माद्देववृषोपमान् राजभ्यो बिभ्यतः शुभ्रुसमुद्रं शरणं गतान् बलवद्भिः कृतद्वेषान् प्रायस्त्यक्तनृपासनान् अस्पष्टवर्त्मनां पुंसामलोकपथमीयुषाम् आस्थिताः पदवीं शुभ्रुप्रायः सीदन्ति योषितः निष्किञ्चना वयं शश्वन्निष्किञ्चन जनप्रियाः तस्मात् प्रायेण नो ह्याढ्या न भजन्ति सुमध्यमे ययोरात्मसमं वित्तं जन्मैश्वर्याकृतिर्भवः तयोर्विवाहो मैत्री च नोत्तमाधमयोः क्वचित् वैदर्भे तदविज्ञाय त्वया दीर्घसमीक्षया वृता वयं गुणैर्हीना भिक्षुभिश्लाघिता मुधा अथात्मनोऽनुरूपं वै भजस्व क्षत्रियर्षभम् येन त्वमाशिषः सत्या इहामुत्र च लप्स्यसे चैद्यसाल्वजरासन्धदन्तवक्रादयो नृपाः द्विषन्ति मां वरारोहे रुग्मी चापि तवाग्रजः तेषां वीर्यमदान्धानां दृप्तानां स्मयनुत्तये आनीतासि मया स्वद्धा तेजोपहरता सताम् उदासीना वयं नूनन्नस्त्यपत्यार्थकामुकाः आत्मलब्ध्या स्महे पूर्णानेहात्मसदृशाः क्रियाः एतावदुक्त्वा भगवानात्मानं वल्लभामिव मन्यमानामविश्लेषात् तद्दर्पघ्न उपारमत् इति त्रिलोकेशपतेस्तदात्मनः प्रियस्य देव्यः श्रुतपूर्वमप्रियम् आश्रुत्य भीता हुदिजातवेपथुश्चिन्तां दुरन्तां रुदती जगामः पदासु जातेन नखारुणश्रिया भुवं लिखन्त्यश्रुभिरञ्जनासितैः आसिञ्चति कुङ्कुमरूषितौ स्तनौ तस्थावधो मुख्यति दुःखरुद्धवाक् तस्याः सुदुःखभयशोकविनष्टबुद्धेर्हस्ताच्छ्लथद्वलयतो व्यजनं पपात देहश्च विक्लवधियः सहसैव बिभ्यद्रम्भेव वातविहता प्रविकीर्य केशान्। श्रीशुक उवाच तद्दृष्ट्वा भगवान् कृष्णः प्रियायाः प्रेमबन्धनम् हास्यप्रौढिमजानन्त्याः करुणः सोऽन्वकम्पत पर्यङ्कादवरुह्याशुतामुत्थाप्य चतुर्भुजः केशान् समूह्य तद्वक्त्रं प्रामृजत्पद्मपाणिना प्रमृज्याश्रुकले नेत्रे स्तनौ चोपहतौ शुचा आश्लिष्य बाहुना राजन्ननन्यविषयां सतीम् सान्त्वयामास सान्त्वज्ञः कृपया कृपणां प्रभुः हास्यप्रौढेर्भ्रमच्चित्ता मतदर्हां सतां गतिः। श्रीभगवानुवाच मामा वैदर्भ्यसूयेथा जाने त्वां मत्परायणां त्वद्वचः श्रोतुकामेन क्ष्वेलाचरितमङ्गने मुखं च प्रेमसंरम्भस्फुरिताधरमीक्षितुम्
कटाक्षेणारुणापाङ्गसुन्दरभ्रुकुटीतटम् अयं हि परमो लाभो गृहेषु गृहमेधिनाम् यन्नर्मैर्नीयते यामः प्रियया भीरुभाषिणी सैवं भगवता राजन् वैदर्भी परिसान्त्विता ज्ञात्वा तां परिहासोक्तिं प्रियत्यागभयञ्जहौ बभाषे ऋषभं पम्मुसामीक्षति भगवन्मुखम् सव्रीडहासरुचिरस्निग्धापाङ्गेन भारत रुक्मिण्युवाच नन्वेतदेवमरविन्दविलोचनाः यद्वै भवान्न भवतः सदृशो विभूम्नः क्व स्वे महिन्यभिरतो भगवांस्त्यधीशः क्वाहं गुणप्रकृतिरन्यगृहीतपादा सत्यं भयादिव गुणेभ्य उरुक्रमान्तश्येते समुद्र उपलम्भनमात्रात्मा यो नित्यकेन्द्रियगणैः कृतविग्रहस्त्वं त्वत्सेवया नृपपदं विधुतं तमोऽन्धम् त्वत्पादपद्ममकरन्दजुषां मुनीनां वर्त्मस्फुटन् नृपशुभिर्ननु दुर्विभाव्यम् यस्मादलौकिकमिवेहितमीश्वरस्य भूमं स्तवेहितमथो अनुमे भवन्ति निष्किञ्चनोऽनुभवान्न यतोऽस्ति किञ्चिद्यस्मै बलिं बलिभुजोऽपि हरन्त्यजाद्याः नत्वा विदन्त्यसुतृपोऽन्तिकमाढ्यतान्धाः प्रेष्ठः सतां बलिभुजामपि योऽन्तरास्ते त्वं वै समस्तपुरुषार्थमयः फलात्मा यद्वाञ्छया सुमतयो विसृजन्ति कृत्स्नम् तेषां विभो समुदितो भवतः प्रसादस्त्रय्याञ्च यश्चरतयोः सुखदुःखिनोर्न त्वन्यस्तदण्डमुनिभिर्गदितानुभाव आत्मात्मदश्च जगतामिति मे वृतोऽसि मुक्त्वा भवद्भवदुदीरितकालगन्धध्वस्ताशिषोऽब्जभवनाकपतीन् कुतोऽन्यान् सत्यं वचस्तव गदाग्रजयश्च भूपान् विद्राव्यशार्गनिनदेन जहर्थमान् त्वम् सिंहो यथा स्वबलिमीश पशुं स्वभागन्तेभ्यो भयाद्यदुदधिं शरणं प्रपन्नः यद्वाञ्छया नृपशिखामणयोऽङ्गवैन्यजायन्तनाहुषगयादय ऐकपत्यम् राज्यं विसृज्य विविशुरवनमम्बुजाक्षसीदन्ति नानुपदवीन्त इहास्थिताः किम् का स्त्री वृणीत तव पादसरोजगन्धमाघ्राय सन्मुखरितं जनतापवर्गम् लक्ष्म्यालयन्त्वविगणय्य गुणालयाढ्यं मर्त्याशिषोरुभयमर्थविविक्तदृष्टिः तन्त्वानुरूपमभजन् जगतामधीशमात्मानमत्र च परत्र च कामरूपम् स्यान्मे तवाङ्घ्रिशरणं श्रुतिभिर्भ्रमत्या ये वै भजन्ति त उयान्त्यनृतापवर्गम् कस्यास्युरच्युतृपा भवतोपदिष्टा स्त्रीणां गृहेषु खरगोष्वबिडालभृत्याः यत्कर्णमूलमरिकर्षणनोपयायाद्युष्मत्कथामृडविरिञ्च सभासु गीता त्वक्ष्मश्रुरोमनखकेशपिनद्धमन्तर्मां सास्थिरक्तकृमिविड्भरितान्त्रवीतम् जीवच्छवं भजति काममतिर्विमूढा याते पदाब्जमकरन्दमजिघ्रती स्त्री अस्त्यम्बुजाक्षममते चरणानुराग आत्मन् रतस्य मयि चानतिरिक्तदृष्टेः यर्ह्यस्य वृद्धय उपात्तरज्योतिमात्रो मामीक्षसे तदुहनः परमानुकम्पा नैवालीकं भवत्येव वचस्ते मधुसूदन अम्बाया इव हि प्रायः कन्यावादरतिः क्वचित् मुग्धायाश्चापि पुंश्चल्या मनोभ्येति नवन्नवम् बुधो सतीन्न बिभ्रयात्तां बिभ्रदुभयच्युतः श्रीभगवानुवाच साध्वेतच्छ्रोतुकामैस्त्वं राजपुत्रि प्रलम्भिता ममोदितं यदन्वर्थं सर्वं तत्सत्यमेव हि यं यं कामयसे कामं मयि कामय कामिनी सन्ति ह्येकान्तभक्ता यास्तव कल्याणि नित्यदा उपलब्धं पतिप्रेमपातिव्रत्यं च ते नघे यद्वाक्यैश्चोद्यमानाया न धीर्मय्यपकर्षिता ये मां भजन्ति दाम्पत्ये तपसा व्रतचर्यया
कामात्मानोपवर्गेशं मोहिता मम मायया प्राप्यमानिन्यपवर्गसम्पदं वाञ्छन्ति ये सम्पद एव सत्पतिम् ते मन्दभाग्या निरयेऽपि ये स्युर्मात्रात्मकत्वान्निरये सुसङ्गमः दिष्ट्या गृहैश्वर्ययुते मयि त्वया कृतानुवृत्तिर्भवमोचिनी खलैः सुदुष्करासौ सुतरान्दुराशिषो ह्यसुम्भराया विकृतिञ्जुषस्त्रियः न त्वादृशीं प्रणयिनीं गृहिणीं गृहेषु पश्यामि मानिनियया स्वविवाहकाले प्राप्तान् नृपान् विगणय्य रहो रहो मे प्रस्थापितो द्विज उपस्थितसत्कथस्य भ्रातुर्विरूपकरणं युधिनिर्जितस्य प्रोद्वाहपर्वणि च तद्वधमक्षगोष्ठ्याम् दुःखं समुत्थमसहोस्मदयोगभीत्या नैवाब्रवीः किमपि तेन वयञ्जितास्ते दूतस्त्वयात्मलभने सुविविक्तमन्त्रः प्रस्थापितो मयि चिरायति शून्यमेतत् मत्वा जिहासुरिदमङ्गमनन्ययोग्यं तिष्ठेस्ततस्त्वयि वयं प्रतिनन्दयामः श्रीशुक उवाच एवं सौरतसल्लापैर्भगवान् देवकीसुतः स्वरतो रमया रेमे नरलोकं विडम्बयन् तथान्यासामपि स्त्रीणां गृहेषु गृहवानिव आस्थितो गृहमेधीयान् धर्मां लोकगुरुर्जुषन् श्रीशुक उवाच एकैकशस्ताः कृष्णस्य पुत्रान् दशदशाबलाः अजीजनन्ननवमान् पितुः सर्वात्मसम्पदा गृहादनपगं वीक्ष्य राजपुत्र्योच्युतं स्थितम् आत्मनो मंसतप्रेष्ठन्न तत्तत्त्वविदस्त्रियः चार्वब्जकोशवदनायतचारुनेत्रसप्रेमः सरसवीक्षितवल्गुजल्पैः सम्मोहिता भगवतो न मनो विजेतुं स्वैर्विभ्रमैः समशकन् वनिता विभूम्नः स्मायावलोकलवदर्शितभावहारिभ्रूमण्डलप्रहितसौरतमन्त्रशौण्डैः पत्न्यस्तु षोडशसहस्रमनङ्गबाणैर्यस्येन्द्रियं विमथितुं करणैर्न शेकुः या स्वीप्सितं स्वभवनेष्वधिरूढमुच्चैर्लक्ष्म्येकधामसरसप्लुतवीक्षणेन ऐक्षंसतामपि पतिं च सतीः कटाक्षैस्थूणान्तरेण नवसङ्गमलज्जयेव रामागृहे विहरतः पुरतः कराभ्यां बद्धे क्षणास्वदयितस्य मुदा हसन्त्यः गात्रान्तराण्यपि दधुर्निजपूरुषस्य क्लेशावहान्यपि तदङ्गजभङ्गभीताः तासां या दशपुत्राणां कृष्णस्त्रीणां पुरोदिताः अष्टौ महिष्यस्तत्पुत्रान् प्रद्युम्नादीन् गृणन्ति तान् चारुदेष्णः सुदेष्णश्च चारुदेहश्च वीर्यवान् सुचारुश्चारुगुप्तश्च भद्रचारुस्तथा परे चारुचन्द्रोति चारुश्च चारुमान् दशमो हरेः प्रद्युम्न प्रमुखा जाता रुग्मिण्या नवमाः पितुः भानुः सुभानुस्वर्भानुः प्रभानुर्भानुमांस्तथा चन्द्रभानुर्बृहद्भानुरभिभानुस्तथाष्टमः श्रीभानुः प्रतिभानुश्च सत्यभामात्मजा दश साम्बः सुमित्रः पुरुजिच्छतजिच्च सहस्रजित् विजयश्चित्रकेतुश्च वसुमान् द्रविणः क्रतुः जाम्बवत्याः सुताः ह्येते साम्बाद्याः पितृसम्मताः भानुश्चन्द्रोश्वसेनश्च चित्रगुरुवेगवान् वृषः आमः शङ्कुर्वसुः श्रीमान् कृतिर्नाग्नजितेः सुताः श्रुतः कविर्वृषो वीरः सुबाहुर्भद्र एकलः शान्तिर्दर्शः पूर्णमास्यः कालिन्द्याः सोमकोपरः प्रघोषो गात्रवान् सिद्धो बलः प्रबल ऊर्ध्वगः माद्र्याः पुत्रा महाशक्तिः सह ओजोपराजितः वृकोर्हको नीलो नीलो बह्वन्नोन्नाद एव च महाशः पवनो वह्निर्मित्रविन्दात्मजाः कृतिः सङ्ग्रामजिद्बृहत्सेनः शूरः प्रहरणो रिजित्
जयः सुभद्रो भद्राश्वो वाम आयुश्च सत्यकः दीप्तिमांस्ताम्रपत्राद्या रोहिण्यास्तनया हरेः प्रद्युम्नाच्चानिरुद्धो भूद्रुग्मवत्यां महाबलः पुत्र्याञ्च रुग्मिणो राजन्नाम्ना भोजकटे पुरे एतेषां पुत्रपौत्राश्च बभूवुः कोटिशो नृप मातरः कृष्णभार्याणां सहस्राणि च षोडश राजोवाच कथं रुग्म्यरिपुत्राय प्रादाद्दुहितरं युधि कृष्णेन परिभूतस्तं हन्तुं रन्ध्रं प्रतीक्षते एतदाख्याहि मे ब्रह्मन् द्विषोर्वैवाहिकीं क्रियाम् अनागतमतीतं च वर्तमानमतीन्द्रियम् विप्रकृष्टं व्यवहितं सम्यक् पश्यन्ति योगिनः। श्रीशुक उवाच यद्यप्यनुस्मरन् वैरं रुग्मी कृष्णावमानितः व्यतरद्भागिनेयाय सुतां कुर्वन् स्वसुः प्रियम् तदेवानुस्मरन् वैरं रुग्मी कृष्णावमानितः तोषयामास तपसा श्रीशैलनिलयं हरम् तपसाराधितो रुद्रो रुग्मिणा वरदर्शभः वरेण छन्दयामास स च वव्रे दृढं धनुः अजेयं शत्रुसङ्घानामभेद्यं त्रिदशैरपि तथेति कार्मुकं दत्त्वा वाक्यं चोवाच शङ्करः यदा विरुध्यसे विष्णौ तदेतत्कार्मुकं नृप हित्वा तदा त्वामामेव प्रतिपत्स्यति नान्यथा इत्युक्त्वा कार्मुकं दत्त्वा शङ्करो न व्यदृश्यत सोऽपि लब्धवरो राजा प्राप्य भोजकटं पुरम् तेन चापेन सकलान् नृपान् प्रख्यातपौरुषान् वशीचकारसङ्ग्रामे रुग्मी कृष्णमृते नृप विरोद्धुं वासुदेवेन रुग्मी नैवाकरोन्मनः धनुर्लोभान्महाराजन मैत्रीमप्यकल्मषाम् यद्यप्यनुस्मरन् वैरं गिरिशस्य स्मरन् वचः वृतस्वयंवरे साक्षादनङ्गोऽङ्गयुतस्तया राज्ञः समेतान् निर्जित्य जहारैकरथो युधि अनिरुद्धो रुग्मवत्यान् तस्यां जज्ञे महारथः जहारयन् चित्रलेखा बाणपुत्र्या प्रचोदिता सहस्रबाहुर्बाणश्च यत्कृते द्विभुजोऽभवत् रुग्मिण्यास्तनयां राजन् कृतवर्मसुतो बली उपयेमे विशालाक्षः कन्यां चारुमतीं किल दौहित्रायानिरुद्धाय पौत्रीं रुग्म्य ददाद्धरेः रोचनां बद्धवैरोऽपि स्वसुः प्रियचिकीर्षया जानन्न धर्मं तद्योगं स्नेहपाशानुबन्धनः तस्मिन्नभ्युदये राजन् रुग्मिणी रामकेशवौ पुरं भोजकटं जग्मुः साम्बप्रद्युम्नकादयः तस्मिन् प्रवृत्त उद्वाहे कलिङ्गप्रमुखा नृपाः दृप्तास्ते रुग्मिणं प्रोचुर्बलमक्षैर्विनिर्जय अनक्षज्ञो बलो राजन्नपि तद्व्यसनी महान् इत्युक्तो बलमाहूयतेनाक्षैरुग्म्यदीव्यत शतं सहस्रमयुतं रामस्तत्राददे पणम् तन्तुरुग्म्यजयत्तत्र कलिङ्गः प्राहसद्बलम् दन्तान् सन्दर्शयन्नुच्चैर्नामृष्यत्तद्धलायुधः ततो लक्षं रुग्म्यगृह्णाद्ग्लहन्तदजयद्बलः जितवानहमित्याह रुग्मी कैतवमाश्रितः मन्युनाक्षुभितः श्रीमान् समुद्र इव पर्वणि जातारुणाक्षोतिरुषान्यर्बुदं ग्लहमाददे तञ्चापि जितवान् रामो धर्मेण छलतोऽब्रवीत् रुग्मी जितं मयात्रे मे वदन्तु प्राश्निका इति तथेत्याह कलिङ्गोऽपि दन्तान् सन्दर्श्यसीरिणः ततः कोपपरीतात्मा तूष्णीमासीद्धलायुधः तदा ब्रवीन्नभो वाणी बलेनैव जितो ग्लहः
धर्मतो वचनेनैव रुग्मी वदति वै मृषा तामनादृत्य वैदर्भो दुष्टराजन्यचोदितः सङ्कर्षणं परिहसन् बभाषे कालचोदितः नैवाक्षको विदायूयं गोपाला वनगोचराः अक्षैर्दीव्यन्ति राजानो बाणैश्च नभवादृशाः रुग्मिणैवमधिक्षिप्तो राजभिश्चोपहासितः क्रुद्धस्त्वष्टापदेनैनं जघानोद्वाहपर्वणि कलिङ्गराजन्तरसा गृहीत्वा दशमे पदे दन्तानपातयत्क्रुद्धो यो हसद्विवृतैर्द्विजैः अन्ये निर्भिन्नबाहूरुशिरसो रुधिरोक्षिताः राजानो दुद्रुवुर्भीता बलेन परमार्दिताः निहते रुग्मिणीश्यालेन ब्रवीत् साध्वसाधुवा रुग्मिणी बलयो राजन् स्नेहभङ्गभयाद् हरिः अथानिरुद्धं सह भार्यया वरं रथं समारोप्य ययुः कुशस्थलीम् रामादयो भोजकटाद्दशार्हकाः सिद्धाखिलार्था मधुसूदनाश्रयाः राजोवाच बाणस्य तनयामूषामुपयेमे यदूत्तमः तत्र युद्धमभूद्घोरं हरिशङ्करयोर्महत् एतत्सर्वं महायोगिन् समाख्यातुं त्वमर्हसि बाणः पुत्रशतज्येष्ठो बलेरासीन्महात्मनः येन वामनरूपाय हरये दायिमेदिनी तस्यौरसः सुतो बाणः शिवभक्तिरतः सदा मान्यो वदान्यो धीमाश्च सत्यसन्धो दृढव्रतः शोणिताख्ये पुरे रम्ये स राज्यमकरोत्पुरा तस्य शम्भोः प्रसादेन किङ्करा इव ते मराः सहस्रबाहुर्वाद्येन ताण्डवे तोषयन् मृडम् भगवान् सर्वभूतेशः शरण्यो भक्तवत्सलः वरेण छन्दयामास सतं वव्रे पुराधिपम् स एकदाह गिरिशं पार्श्वस्थं वीर्यदुर्मदः किरीटेनार्कवर्णेन संस्पृशंस्तत्पदाम्बुजम् नमस्ये त्वां महादेवलोकानां गुरुमीश्वरम् पुंसामपूर्णकामानां कामपूरामराङ्घ्रिपम् दोसहस्रं त्वया दत्तं परं भाराय मे भवत् त्रिलोक्यां प्रतियोद्धारन्न लभे त्वदृते समम् कण्डूत्या निभृतैर्दोर्भिर्युयुत्सुर्दिग्गजानहम् आद्यायाञ्चूर्णयन्नद्रीन् भीतास्तेऽपि प्रदुद्रुवुः तच्छ्रुत्वा भगवान् क्रुद्धः केतुस्ते भज्यते यदा त्वद्दर्पघ्नं भवेन्मूढसंयुगं मत्समेन ते इत्युक्तः कुमतिर्हृष्टः स्वगृहं प्राविशन् नृप प्रतीक्षन् गिरिशादेशं स्ववीर्यनशनं कुधीः तस्योषा नाम दुहिता स्वप्ने प्राद्युम्निना रतिम् कन्या लभत कान्तेन प्रागदृष्टश्रुतेन सा तत्र तमपश्यन्ती क्वासि कान्तेति वादिनी सखीनां मध्य उत्तस्थौ विह्वला व्रीडिता भृशम् बाणस्य मन्त्री कुम्भाण्डश्चित्रलेखा च तत्सुता सख्यपृच्छत्सखीमूषां कौतूहलसमन्विता कन्त्वं मृगयसे सुभ्रुकीदृशस्ते मनोरथः हस्तग्राहन्नतेऽद्यापि राजपुत्र्युपलक्षये उषोवाच दृष्टः कश्चिन्नरस्वप्ने श्यामः कमललोचनः पीतवासा बृहद्बाहुर्योषितां हृदयङ्गमः तमहं मृगयेकान्तं पाययित्वाधरं मधु क्वापि यातस्पृहयतीं क्षिप्त्वा मां वृजिनार्णवे चित्रलेखोवाच व्यसनन्ते पकर्षामि त्रिलोक्यां यदि भाव्यसे तमानेष्ये नरं यस्ते मनोहर्ता तमादिश इत्युक्त्वा देवगन्धर्वसिद्धचारणपन्नगान्
दैत्यविद्याधरान् यक्षान् मनुजांश्च यथा लिखत् मनुजेषु च सा वृष्णीन् शूरमानकदुन्दुभिम् व्यलिखद्रामकृष्णौ च प्रद्युम्नं वीक्ष्य लज्जिता अनिरुद्धं विलिखितं वीक्ष्योषा वाङ्मुखी ह्रिया सोऽसावसाविति प्राह स्मयमाना महीपते चित्रलेखा तमाज्ञाय पौत्रं कृष्णस्य योगिनी ययौ विहाय सा राजन् द्वारकां कृष्णपालिताम् तत्र सुप्तं सुपर्यङ्के प्राद्युम्निं योगमास्थिता गृहीत्वा शोणितपुरं सख्यै प्रियमदर्शयत् सा च तं सुन्दरवरं विलोक्य मुदितानना दुष्प्रेक्ष्ये स्वगृहे पुंभीरे मे प्राद्युम्निना समम् परार्घ्यवासस्रगन्धधूपदीपासनादिभिः पानभोजनभक्ष्यैश्च वाक्यैः शुश्रूषयार्चितः गूढः कन्यापुरे शश्वत्प्रवृद्धस्नेहया तया नाहर्गणान् स बुबुधे उषयापहृतेन्द्रियः तान् तथा यदुवीरेण भुज्यमानां हतव्रताम् हेतुभिर्लक्षयाञ्चक्रुराप्रीतान् दुरवच्छदैः भटा आवेदयाञ्चक्रुराजंस्ते दुहितुर्वयम् विचेष्टितं लक्षयामः कन्यायाः कुलदूषणम् अनपायिभिरस्माभिर्गुप्तायाश्च गृहे प्रभो कन्याया दूषणं पुंभिर्दुष्प्रेक्षाया न विद्महे ततः प्रव्यथितो बाणो दुहितुः श्रुतदूषणः त्वरितः कन्यकागारं प्राप्तो द्राक्षीद्यदूद्वहम् कामात्मजन्तं भुवनैकसुन्दरं श्यामं पिशङ्गाम्बरमम्बुजेक्षणम् बृहद्भुजं कुन्तलकुण्डलत्विषा स्मितावलोकेन च मण्डिताननम् दिव्यन्तमक्षैः प्रिययाभिर्म्णया तदङ्गसङ्गस्तनकुङ्कुमस्रजम् बाह्वोर्दधानं मधुमल्लिकाश्रितान् तस्याग्र आसीनमवेक्ष्य विस्मितः सतं प्रविष्टं वृतमाततायिभिर्भटैरनेकैरवलोक्य माधवः उद्यम्य सौर्वं परिघं व्यवस्थितो यथान्तको दण्डधरो जिघांसया जिघृक्षया तान् परितः प्रसर्पतः शुनो यथा सूकरयूथपोहनत् ते हन्यमाना भवनाद्विनिर्गता निर्भिन्नमूर्धोरुभुजाः प्रदुद्रुवुः तन्नागपाशैर्बलिनन्दनो बलीघ्नतं स्वसैन्यं कुपितो बबन्धः ऊषाभृशं शोकविषादविह्वला बद्धन्निरीक्ष्याश्रुकलाक्ष्यरोदिषत् अपश्यताञ्चानिरुद्धं तद्बन्धूनाञ्च भारत चत्वारो वार्षिका मासा व्यतीयुरनुशोचताम् नारदात्तदुपाकर्ण्यवार्तां बद्धस्य कर्म च प्रययुः शोणितपुरं वृष्णयः कृष्णदेवताः प्रद्युम्नो युधानश्च गदः साम्बोऽथ सारणः नन्दोपनन्दभद्राद्या रामकृष्णानुवर्तिनः अक्षौहिणीभिर्द्वादशभिः समेताः सर्वतो दिशम् रुरुधुर्बाणनगरं समन्तात् सात्वतर्षभाः भज्यमानपुरोद्यानप्राकाराट्टालगोपुरम् प्रेक्षमाणोरुषाविष्टस्तुल्यसैन्योऽभिनिर्ययौ बाणार्थे भगवान् रुद्रः ससुतैः प्रमथैर्वृतः आरुह्य नन्दी वृषभं युयुधे रामकृष्णयोः आसीत् सुतुमुलं युद्धमद्भुतं रोमहर्षणम् कृष्णशङ्करयो राजन् प्रद्युम्नगुहयोरपि कुम्भाण्डकूपकर्णाभ्यां बलेन सह संयुगः साम्बस्य बाणपुत्रेण बाणेन सह सात्यकेः ब्रह्मादयः सुराधीशा मुनयः सिद्धचारणाः गन्धर्वाप्सरसो यक्षा विमानैर्द्रष्टुमागमन् शङ्करानुचराञ्छौरिर्भूतप्रमथगुह्यकान् डाकिनीर्यातु धानाश्च वेतालान् सविनायकान् प्रेतमातृपिशाचांश्च कूष्माण्डान् ब्रह्मराक्षसान्
द्रावयामास तीक्ष्णाग्रैः शरैः शार्गधनुश्च्युतैः पृथग्विधानि प्रायुङ्क्तपिनाक्यस्त्राणि शार्गिणे प्रत्यस्त्रैः शमयामास शार्ङ्गपाणिरविस्मितः ब्रह्मास्त्रस्य च ब्रह्मास्त्रं वायव्यस्य च पार्वतम् आग्नेयस्य च पार्जन्यन्नैजं पाशुपतस्य च मोहयित्वा तु गिरिशं जृम्भणास्त्रेण जृम्भितम् बाणस्य पृतनां शौरिर्जघानासि गदेषुभिः स्कन्दः प्रद्युम्नबाणौघैरर्द्यमानः समन्ततः असृग्विमुञ्चन् गात्रेभ्यः शिखिना पाक्रमद्रणात् कुम्भाण्डः कूपकर्णश्च पेततुर्मुसलार्दितौ दुद्रुवुस्तदनीकानि हतनाथानि सर्वतः विशीर्यमाणं स्वबलं दृष्ट्वा बाणोऽत्यमर्षणः कृष्णमभ्यद्रवत्सङ्ख्ये रथी हित्वैव सात्यकिम् धनूंशाकृष्य युगपद्बाणः 500 वै एकैकस्मिञ्छरौ द्वौ सन्दधे रणदुर्मदः तानि चिच्छेद भगवान् धनूंषि युगपद्धरिः सारथिं रथमश्वांश्च हत्वा शङ्खमपूरयत् तन्माता कोटरी नाम नग्ना मुक्तशिरोरुहा पुरोवतस्थे कृष्णस्य पुत्रप्राणरिरक्षया ततस्तिर्यङ्मुखो नग्नामनिरीक्षन् गदाग्रजः बाणश्च तावद्विरथश्छिन्नधन्वा विशत्पुरम् विद्राविते भूतगणे ज्वरस्तु त्रिशिरास्त्रिपात् अभ्यधावतदाशार्हन् दहन्निव दिशो दश अथ नारायणो देवस्तन् दृष्ट्वा व्यसृजज्वरम् माहेश्वरो वैष्णवश्च युयुधाते ज्वरावुभौ माहेश्वरः समाक्रन्दन् वैष्णवेन बलार्दितः अलब्ध्वा भयमन्यत्र भीतो माहेश्वरो ज्वरः शरणार्थी हृषीकेशं तुष्टावप्रयताञ्जलिः नमामि त्वानन्तशक्तिं परेशं सर्वात्मानं केवलं ज्ञप्तिमात्रम् विश्वोत्पत्तिस्थानसंरोधहेतुं यत्तद्ब्रह्म ब्रह्मलिङ्गं प्रशान्तम् कालो दैवं कर्म जीवस्वभावो द्रव्यं क्षेत्रं प्राण आत्मा विकारः तत्सङ्घातो बीजरोह प्रवाहस्त्वन्मायैषा तन्निषेधं प्रपद्ये नानाभावैर्लीलयैवोपपन्नैर्देवान् साधूल्लोकसेतून् बिभर्षि हंस्युन्मार्गान् हिंसया वर्तमानान् जन्मैतत्ते भारहाराय भूमेः तप्तो हन्ते तेजसा दुस्सहेन शान्तोग्रेणात्युल्बणेन ज्वरेण तावत्तापो देहिनां तेऽङ्घ्रिमूलन्नो सेवेरन् यावदाशानुबद्धाः श्रीभगवानुवाच त्रिशिरस्ते प्रसन्नोऽस्मि व्येतु ते मज्वराद्भयम् यो नौ स्मरति संवादं तस्य त्वन्न भवेद्भयम् इत्युक्तोच्युतमानम्यगतो माहेश्वरो ज्वरः बाणस्तु रथमारूढः प्रागाद्योत्स्यञ्जनार्दनम् ततो बाहुसहस्रेण नानायुधधरोऽसुरः मुमोच परमक्रुद्धो बाणाश्चक्रायुधे नृप तस्यास्यतोऽस्त्राण्यसकृच्चक्रेण क्षुरनेमिना चिच्छेद भगवान् बाहून् शाखा इव वनस्पतेः बाहुषु छिद्यमानेषु बाणस्य भगवान् भवः भक्तानुकम्प्युपव्रज्य चक्रायुधमभाषत श्रीरुद्र उवाच त्वं हि ब्रह्म परं ज्योतिर्गूढं ब्रह्मणि वाङ्मये यं पश्यन्त्यमलात्मान आकाशमिव केवलम् नाभिर्नभोऽग्निर्मुखमम्बुरेतोद्यौ शीर्षमाशा श्रुतिरङ्घ्रिरुवि चन्द्रो मनो यस्य दृगर्क आत्मा अहं समुद्रो जठरं भुजेन्द्रः रोमाणि यस्यौषधयोऽम्बुवाहाः केशाविरिञ्चोधिषणा विसर्गः प्रजापतिर्हृदयं यस्य धर्मः स वै भवान् पुरुषो लोककल्पः
तवावतारोऽयमकुण्ठधामन् धर्मस्य गुप्त्यै जगतो भवाय वयं च सर्वे भवतानुभाविता विभावयामो भुवनानि सप्त त्वमेकाद्यः पुरुषो द्वितीयस्तुर्यस्वदृग्हेतुरहेतुरीशः प्रतीयसेथापि यथा विकारं स्वमायया सर्वगुणप्रसिद्ध्यै यथैव सूर्योऽपि हितश्छायया स्वया छायाञ्च रूपाणि च सञ्चकास्ति एवं गुणेनापि हितो गुणांस्त्वमात्मप्रदीपो गुणिनश्च भूमन् यन्मायामोहितधियः पुत्रदारगृहादिषु उन्मज्जन्ति निमज्जन्ति प्रसक्ता वृजिनार्णवे देवदत्तमिमं लब्ध्वा नृलोकमजितेन्द्रियः यो नाद्रियेत त्वत्पादौ स शोच्यो ह्यात्मवञ्चकः यस्त्वां विसृजते मर्त्य आत्मानं प्रियमीश्वरम् विपर्ययेन्द्रियार्थार्थं विषमत्यमृतं त्यजन् अहं ब्रह्माथ विबुधा मुनयश्चामलाशयाः सर्वात्मना प्रपन्नास्त्वामात्मानं प्रेष्ठमीश्वरम् तन्त्वा जगत्स्थित्युदयान्तहेतुं समं प्रशान्तं सुहृदात्मदैवम् अनन्यमेकं जगदात्मकेतं भवापवर्गाय भजामदेवम् अयं ममेष्टोदयितोऽनुवर्ती मया भयं दत्तममुष्यदेव सम्पाद्यतां तद्भवतः प्रसादो यथा हिते दैत्यपतौ प्रसादः श्रीभगवानुवाच यदात्थ भगवंस्त्वन्नः करवामप्रियं तव भवता यद्व्यवसितं तन्मे साध्वनुमोदितम् अवध्योऽयं मयाप्येष वैरोचनिसुतोऽसुरः प्रह्लादाय वरो दत्तो न वध्यो मे तवान्वयः दर्पोपशमनायास्य प्रवृक्णा बाहवो मया सूदितं च बलं भूरि यच्च भारायितं भुवः चत्वारोऽस्य भुजाः शिष्टा भविष्यन्त्यजरामराः पार्षदमुख्यो भवतो न कुतश्चिद्भयोऽसुरः इति लब्ध्वा भयं कृष्णं प्रणम्य शिरसा सुरः प्राद्युम्निं रथमारोप्य स वध्वा समुपानयत् अक्षौहिण्या परिवृतं सुवासः समलङ्कृतम् सपत्नीकं पुरस्कृत्य ययौ रुद्रानुमोदितः स्वराजधानीं समलङ्कृतान् ध्वजैः सतोरणैरुक्षितमार्गचत्वराम् विवेशशङ्खानकदुन्दुभिस्वनैरभ्युद्यतः पौरसुहृद्विजातिभिः य एवं कृष्णविजयं शङ्करेण च संयुगम् संस्मरेत् प्रातरुत्थाय न तस्य स्यात् पराजयः।